శ్రీవారి కళ్యాణ ఉత్సవం. గృహస్థులందరూ సంకల్పం చెప్పుకోవాలండి. ముందుగానే చెప్పిన విధంగా తిరిగి చెప్పాలి. శ్రీ గురుభ్యో నమః. శ్రియః కాంతాయ కళ్యాణ నిధజేర్దినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థ విదే వికనసే నమః. శృతి స్మృతి నదీపూర్ణం శాస్త్రకల్లోల శంకులం విష్ణుభక్తి యుదకం శుద్ధం వందే శ్రీ వికనోర్నవం. శ్రీ గోవింద గోవింద గోవింద. అద్య శ్రీ మహావిష్ణోః ఆజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్ధే శ్రీ శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాసస్వామినః దివ్య సన్నిధౌ కళ్యాణమండపే అస్మిన్ వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠీ సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభదిదౌ శ్రీ శ్రీనివాసస్వామినః ప్రీత్యర్థం మమ గోత్రోద్భవస్య
ఇప్పుడు మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య ఇప్పుడు మీ యొక్క పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య ఇప్పుడు మీ యొక్క భార్య పేరు చెప్పుకోవాలి. సపుత్రకస్య ఇప్పుడు మీ యొక్క పిల్లల పేరు చెప్పుకోండి. సహ కుటుంబస్యాం ఇప్పుడు మీ యొక్క కుటుంబ సభ్యుల పేరు చెప్పుకోవాలి. మీ యొక్క కోరికలను ప్రార్థనలు మనసులో స్వామివారికి విన్నవించవలసినది. చెప్పండి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య ఆనుకూల్య సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః కరుణ కటాక్ష వీక్షణ పరిపూర్ణ అనుగ్రహ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమినీలా సమేతస్య శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పితమస్తు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. తదేవ లగ్నం సుదనం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపదే తేంగృకం స్మరామి. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ వృజజోర్బోధి ధ్రువాణీ ధర్మధిర్మమ స్మృతే సకల కళ్యాణ భాజనం యత్ర జాయతే పురుషోత్తమదం నిత్యం ప్రజామి శరణం హరిం. లాభస్తేషాం నిగస్తేషాం కుతస్తేషాం పరాభవః ఏషామిందే హృదస్యామోర్ధయస్తో జనార్దనః ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూజో భూజో నమామ్యహం ప్రాణానాయమ్య. ఓం భూః.
अद्यमयां पूर्वोक्त एवं गुणविदेजनविदिष्टायामस्यां सुपदिदो अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूमिनीलासमेत श्रीश्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं शुद्धिपुण्याः वाचनं करिष्ये आदौ निर्विघ्नेन परिसमावाप्त्यर्थं विश्वक्षेणाराधनं करिष्ये तदङ्गकलशाराधनं करिष्ये दारादुतप्तत्सुतमानतेषु सरत्सरित्सु परिपूरितेषु अभोमि गृह्णं प्रतिपादयिष्ये ऋणोमि दत्ताकुं सुचरकुं सुचर्म इदमापशिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमाः पूताः पूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः एते शतं वर्णये सहस्रं जग्निजाः पाशा मितदाः पुरुत्राः तेभ्यो न इन्द्रस्य वितोत विष्णुर्विश्वे देवा अमुञ्चन्तु मरुतस्वस्य वोम्बो वर्णमावाहयामि प्रचेदसमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः इदमासन वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः पुण्यपुष्पैः पूजयामि वरुणाय नमः ग्लोपहार निवेदयामि ताम्बूलं समर्पयामि वरुणाय नमः सर्वोपचारान् समर्पयामि सुप्रेत सुप्रसन्नो वरदो भवतु वोमाग्नेजोजस्मात् प्रजामहे त्वा विश्वे चिदात्मन्महितो न शम्भो वैराजन्ते सुखदन्निदत्तां प्रैषामदेशो विबुधानामनादिः यामे सस्तान्दनितान् ददातु वोम्बो विश्वक्षेणमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायनमावाहयामि तद्दक्षिणे सूत्रवते मावाहयामि वामे जयामावाहयामि विश्वक्षेणाय नमः इदमासन विश्वक्षेणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्षेणाय नमः पुण्यपुष्पैः पूजयामि विश्वक्षेणाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानपायिने नमः सूत्रवत्यै नमः विश्वक्षेणाय नमः पुण्यपुष्पैः पूजयामि गुलोपहार निवेदयामि ताम्बूलं समर्पयामि विश्वक्षेणाय नमः सर्वोपचारान् समर्पयामि सुप्रीत सुप्रसन्नो वरदो भवतु भवद्वृणज्ञः सुपुण्याहं करोमि कुरुष्मात् स्वस्तु प्रोक्षितमस्तु अस्तु प्रजापति प्रियतां प्रियतां प्रजापतिः श्याम यन्तुकोराणि श्याम यन्तुपापानि श्याम यन्त्वा एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि श्याम यन्तुकोराणि श्याम यन्तुपापानि श्याम यन्त्वा एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि श्याम यन्तुकोराणि श्याम यन्तुपापानि श्याम यन्त्वा एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि वों मतो देवावन्तु न यदा विट्टर्विजक्रमे पृथिव्या सप्तधामभिः इदं विट्टर्विजक्रमे त्रेधानितदेपदं समो नमस्य वागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाब्जः तदो धर्माणि धारयन् विष्णाकर्माणि विस्कतयदो व्रतानि मस्पदे इन्द्रस्वजुज्जस्का तद्विष्णो परमं पदकं तदा पश्यन्ति शौर्यः दिवे वदक्षुरादतं तद्विप्रासो विपण्यवो जागृभागं तस्कमिन्ददे विष्णोर्यत्परमं पदं भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्ये माक्षिभिर्यजत्राः स्तनैरङ्गैः सुष्ठुवागं स्वस्तनोभिर्यसेम देवहितं यदायोः शतमिन्न शरदो अन्त्यदेवा यत्राणश्चक्राचरसन्तनोराः पुत्रासो यत्र पितरो भवन्ति मानो मध्याह्ने ऋषदा युद्गन्तोः अतिथिर्झोरतिथिरन्तरिक्षम् अतिथिर्माता पिता च पुत्रः विश्वे देवादितिः पञ्चजन अतिथिर्जातमतिथिर्जनित्वं यत्पुण्यन्नक्षत्रं तद्भट्कुर्वेदोपजुषं यदा वै सूर्यवदेते अथ नक्षत्रं जेते यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वेत्कारे स्यात् पुण्याः एव कुरुते प्राणानायम्यां पश्यां सुपतिदौत्रे श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं प्रवन्तो प्रवन्तो क्रमणे त्वत्तेरुत्तुं भवन्तो प्रवन्तो क्रमरज्जनां वृद्धिः समृद्धिः पुण्याहं समृद्धिः या भोजिट्टामजोपस्थानभोर्जेतदातना महेरणा जदक्षुषे जोवस्य वदमोरजस्तस्य मादयते अनः उषधेर्वमादरः तस्मा अरङ्गपामभोजद्दक्षजा यजन्वद आपो जनगदाचनः दिविस्रयस्मान्तरिक्षे तस्मा पृथिव्या सम्भव ब्रह्मवच्च समसि ब्रह्मवच्च सायत्मा
पवमानस्सु वर्जनः पवित्रेण वचर्षणिः यः पोदासु पुनातुमा पुनन्तु मा देवजनाः पुनन्तु मनवोदिका पुनन्तु विश्व आयुवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मां शुक्रेण देवदीद्यते अग्ने कृत्वा कृतोकं वृणो यत्ते पवित्रमक्षसे अग्ने विदतमन्तराः ब्रह्मदेन पुनीमहे उपाभ्यान् देवसमितः पवित्रेण धवेन च पावमानीर्योद्येते ऋषभिः समृतं रसो तस्मै सरस्वते गृहे क्षेरकं सर्पिर्मुदोदकं पावमाने स्मस्तयनेः सुतगाय कृतश्च्युतः ऋषभिः समृतोरसः ब्राह्मणे स्मृतकं हिदौ येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रो सदोद्यामुखं जरण्मयो तेन ब्रह्मविदोपजं पूतं ब्रह्म पुनेमहे इन्द्रस्य नेते सह मा पुनातो सोमस्वस्यावरुणः समेत्य यमो राजा प्रभिर्णापि पुनातु मां जातवेदा मोर्जयन्त्या पुनातो तत्संयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातुभेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्राच्यान् दिशु देवा ऋत्विजो मार्जयन्तान् दक्षिणायान् दिशु मासाः पितरो मार्जयन्ताम् प्रतीच्यान् दिशु गृहाः पशवो मार्जयन्ताम् उदीच्यान् दिश्या भवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वाजान् दिशु यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्ताम् अधोदरादरैर्नागेभ्यो मार्जयन्ताम् वरुणाय नमः विश्वक्षेणाय नमः पुनर्पाद्यर्घ्यं समर्पयामि वरुणाय नमः विश्वक्षेणाय नमः यदा सुगमदास्नानं प्रतिष्ठापयामि क्षोभनार्थं क्षेमाय पुनरागमनाय च
प्राणानायम्यामस्यां सुपतितो श्री श्रीनिवादत्वामिनः वैवागोत्सगन्माङ्गं प्रसिद्धरबन्धपूजाञ्च करिष्ये सन्नो निदत्तां तपसो निदत्तां वयं मृदग्ने मृदये मुराजा ओं भो शेषमावाहयामि नागराजमावाहयामि शास्तिरुषमावाहयामि अनन्तमावाहयामि शेषाय नमः इदमासनं शेषाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि शेषाय नमः पुण्यपुष्पैः पूजयामि शेषाय नमः गुणोपहार निवेदयामि ताम्बूलं समर्पयामि शेषाय नमः सर्वोपचारान् समर्पयामि सुप्रीत सुप्रसन्नो वरदो भवतु ओम स्वस्ति नो मिमेतामश्विना स्वस्ति देव्यतिथि नर्वणः स्वस्ति भूषासुरो ददातु नः स्वस्ति ध्यावा पृथिवी सुचेतुना स्वस्तये वायुरुपप्रभामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो उदरग्नि स्वस्तये देवावद्भ्रुवस्वस्तये स्वस्ति नो रुद्रपार्दं मतः स्वस्ति मित्रावरुणा स्वस्ति भद्रैरेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अददे कृते स्वस्ति बन्दामनुचरेम सूर्याचन्द्रमसामिव पुनर्ददाज्ञादासन्दवेमहे स्वस्तेनन्त्राक्तमरट्टिनेमिर्महद्भूतं वायुसं देवतानां ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभगुं शुभ
स्वामिनः वैवाहिकोत्सकर्माङ्गमोपासनाख्यो आगारकर्म करिष्ये एतोन्मिन्द्रज्ञालयं प्रोक्ष्य एतोन्मिन्द्रं तवां शुद्धं शुद्धेन जाम्ना शुद्धैरुद्धैर्वा वृद्धां संशुद्ध आशीर्वादमुक्तो इन्द्रशुद्धान् आगशुद्धशुद्धभिरूद्भिः मयि देवान्द्रवणमायि जन्तां मय्यासिरस्तु मयि देवहूतिः दैव्याहोतारावन्तपूर्वेरिट्टास्याम तनुवासुपीराः उद्धन्यमानमस्यामेत्यपात्मानं यजमानस्य हन्तो शिवानः सन्तु पृथिवीदन्नो शाता पृथिवीदोकशाता पोतश्चतनेन सौम्या कृणुत्वकं रचनाहोतविकुं तद् तत्सवितुर्वरेण्यं वर्घ्यो देवस्य धीमहि धियो यो न प्रचोदयात् स्थण्डिले भूमिमावाहयामि रेखाजा स्कन्दमावाहयामि रेखा गायत्र्या प्रोक्ष्य जातवेदोऽग्निं गृहीत्वा जातवेदो भुवनस्य रेदो हिजञ्चतपयज्ञनिष्यते अग्निमस्वस्तादिति हव्यकं शमीगर्भाजन्योमजोगोः कृतप्रदेको कृतजोनिरग्ने कृतस्तमिद्यो कृतपस्यान्नं कृतपृषत्वा सरितो ब्रिवन् कृतं ब्रिवन् सरिजाजक्तिदेवान् आजुर्ताग्ने विजोजुषाण कृतप्रदेको कृतजोनिरेदे तत्सवितुर्वरेण्यं वर्घो देवस्य धीमहि धियो यो न प्रचोदयात् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवदविदप्रसुव ओं ब्रह्मजज्ञानं प्रथमं पुरस्तात् विदेम तत्सुरजो वेन आवह स बुद्धिया पमात्कमिट्टा सतस्तजो निमततत्त्वः ओं भो ब्रह्माणमावाहयामि प्रजापतिमावाहयामि हिरण्यगर्भमावाहयामि पितामहमावाहयामि ब्रह्मणे नमः इदमासन सोमो धेनुकं सोमर्वन्तमाचकं सोम वीरङ्कर्मण्यं ददातु साधन्यं विदत्यकं सपेजं मधुश्रवणं यो ददातु तस्मै ओं भो सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमाय नमः इदमासन ब्रह्मसोमाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमाय नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमाय नमः गुलोपानिवेदयामि ताम्बूलं समर्पयामि ब्रह्मसोमाय नमः सर्वोपचारान् समर्पयामि सुप्रीतः सुप्रसन्नो वरदो भवतु ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्ष यज्ञं देवतावर्तयित्वन्नाकृत्य पृष्ठेजमानोऽस्तु सप्तऋषीणागं च कृतां यत्र लोक तत्रैवमग्नं यजमानं च देहि ओं प्रोक्ष्य पात्रादाधावमादाज पवित्रे एस्तो वैष्णव्येस्तो यज्ञये एस्तो वाजभूतेस्तो विष्णो मनसा भूतेस्तो यज्ञस्य पावनेस्तः दिवेत्वा अन्तरिक्षायत्वा पृथिव्यैत्वा पोषायत्वा स्वाहा देवेभ्यः आदित्यव्यञ्जनमसे पश्चिमतो विष्णोस्तोपोसे दक्षिणतो विष्णोस्तोपोसे उत्तरतो विष्णोस्तोपोसे प्राच्यां विष्णोस्तोपोसे श्रुतासे घृतासे ध्रुवासे तारुणासे विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापि नारायणमावाहयामि ब्रह्मं प्रणेष्य यजमानवादं यच्च सोमं प्रणेष्य यजमानवादं यच्च प्रणयज्ञं देवतावर्तयित्वन्नाकृत्य यजमानोऽस्तु सप्तऋषीणागं च कृतां यत्र लोकस्तत्रैवमग्नं यजमानं च देहि ओं प्रणय कोपो जरत्वतपो जरत्व सब्जजन्तान् विषः पात्राणि देव यज्ञाये सब्जजन्तान् विषः पात्राणि देव यज्ञाये दक्षिणवरदो ब्राह्मेण तीर्थेन प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निसोममावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि वसूनावाहयामि मरुतानावाहयामि रुद्राणावाहयामि अपोपस्पृश्य श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनमावाहयामि भूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासयज्ञमावाहयामि यज्ञदेव विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आद्यभागे प्रजापतिगे जुष्टनिर्वपामि इन्द्राजुष्टनिर्वपामि अग्नेजुष्टनिर्वपामि सोमाजुष्टनिर्वपामि अग्नेजुष्टनिर्वपामि सोमाजुष्टनिर्वपामि अग्निसोमाभ्यागुष्टनिर्वपामि प्रजापतिगे जुष्टनिर्वपामि वसुभ्यो जुष्टनिर्वपामि मरुभ्यो जुष्टनिर्वपामि रुद्रेभ्यो जुष्टनिर्वपामि अपोपस्पृश्य श्रीविष्णवे जुष्टनिर्वपामि बृहस्पतये जुष्टनिर्वपामि मित्राय जुष्टनिर्वपामि वरुणाय जुष्टनिर्वपामि आदित्येभ्यो जुष्टनिर्वपामि अश्वभ्यः जुष्टनिर्वपामि पूष्णे जुष्टनिर्वपामि कक्षाय जुष्टनिर्वपामि कक्षदेवतसोमाय जुष्टनिर्वपामि औपासयज्ञाय जुष्टनिर्वपामि यज्ञदेवेभ्यो देवेभ्यो जुष्टनिर्वपामि सर्वदेवेभ्यो जुष्टनिर्वपामि आद्यन्तु प्रतिष्ठयामि चरन्तु प्रतिष्ठयामि अग्ने ज्योतिरसे समिति स्वाहा अमृतनमसि वा ऋणमसि अन्तरजकं रक्ष अन्तरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातयः चिक्पति स्वामणात् त्वच्चित्रेण पवित्रेण बुध सूर्यस्य रश्मिभिः स्वाहा वाक्पति स्वामणात् त्वच्चित्रेण पवित्रेण बुध सूर्यस्य रश्मिभिः स्वाहा देवस्वामणात् त्वच्चित्रेण पवित्रेण बुध सूर्यस्य रश्मिभिः स्वाहा कलशं पूर्णा समितो गृहीत्वा मूलाग्याकुतं स्पर्शयित्वा
అభ్యర్చ్య అక్షత ఆద్య చరుభిః ఇంద్రాయ నమః అగ్నయే నమః యమాయ నమః నిరుతయే నమః వరుణాయ నమః వాజవే నమః కుబేరాయ నమః ఈశానాయ నమః అగ్నయే నమః జాతవేదసే నమః సహోదసే నమః అజిరాప్రమే నమః విషర్పిణే నమః అగ్నిపురుషాయ నమః అదితేను మన్యస్వ అనుమతేను మన్యస్వ సరస్వతేను మన్యస్వ దేవదవిద ప్రసుమా బ్రహ్మన్ సోముగ్ధమాదాస్వా ఆదస్వా సమేత జస్వాహ ఆకార ముహూర్తస్సు ముహూర్తోస్తు పరిదేన్ స్పృష్ప వాజుబ్జాదాగ్నేయ అంతం ప్రజాపతయే స్వాహ నైరుత్యాజీషాణ అంతం ఇంద్రాజ స్వాహ అగ్నయే స్వాహ సోమాజ స్వాహ అగ్నే సోమాభ్యాగు స్వాహ ప్రజాపతయే స్వాహ బ్రహ్మణే స్వాహ వసుభ్య స్వాహ వరుభ్య స్వాహ రుద్రేభ్య స్వాహ అపోపస్పృశ్య శ్రీవిష్ణవే స్వాహ బృహస్పతయే స్వాహ మిత్రాజ స్వాహ వరుణాజ స్వాహ ఆదిత్యేభ్య స్వాహ అశ్వభ్యాగు స్వాహ పూష్ణే స్వాహ కక్షాజ స్వాహ కక్షదేవత సోమాజ స్వాహ ఔపాద్రజ్ఞాజ స్వాహ యజ్ఞదేవేభ్యో దేవేభ్య స్వాహ सर्वदेवेभ्य स्वाहा चुरुन् सावित्रा गृहीत्वा याहुर्जोने ओं भू स्वाहा ओं भुवत् स्वाहा ओं सुवत् स्वाहा ओं भूर्भुवत् सुवत् स्वाहा अतिथेन्वमग्गुस्ताः हनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवदविद प्रासावीः प्राणानाञ्जामस्यां सुपदितो श्री श्रीनिवादत्मामिनः वैवाकोत्सकर्माङ्गमोपासनाख्यो मन्त्रलोपे क्रियालोपे द्रव्यलोपे कालविपर्यासे क्रमविपर्यासे न्यूनातिरिक्तर्वतोज प्रायश्चित्तार्थम् अतो देवादिवैष्णवं ओष्णे अतिथेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवदविद प्रसुभा वों मतो देवावन्दनाय यदा विट्टर्विजक्रमे पृथिव्या सप्तधाम स्वाहा इदं विट्टर्विजक्रमे त्रयधानतदेपदं समूढमस्य पाकं सुरे स्वाहा त्रीणि पदाविजक्रमे विट्टर्गोपादाब्जः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणमुस्कितयतो वृदानि वस्पदे इन्द्रस्य युद्धस्य गा स्वाहा तद्विष्णो परमं पदकं ददा विच्छन्त शौर्यः दिवे वचक्षुरादग्गुस्वाहा तद्विप्राजो विमन्यवो जाग्रवागुं तत्त्वमिन्ददे विष्णोर्यत् परमं पदग्गुस्वाहा ओं भू स्वाहा ओं भुवत्वाहा ओं दुवत्वाहा ओं भूर्भुवत्तु वत्वाहा अदितेन्वमग्गुस्तानमदेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवदविद प्रासावीः ఆడరు పాడరు అప్సరు గణము ఆడరు పాడరు అప్సరు గణము వీడే మూలిందరు విభవము నేడు వీడే మూలిందరు విభవము నేడు ఆడరు పాడరు అప్సరు గణము వీడే మూలిందరు విభవము నేడు ఆడరు పాడరు అప్సరు గణము ఆడరు పాడరు అప్సరు గణము కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే తెమలుచు మ్రోసెను దివ్య దుందుభులు గమనించరు దివి గల దేవతలు తెమలుచు మ్రోసెను దివ్య దుందుభులు గమనించరు దివి గల దేవతలు ఆడరు పాడరు అప్సరు గణము వీడే మూలిందరు విభవము నేడు
గలగలక్ష్మీ విభుని పెండ్లికిని బలసి అంకురార్పణమదివో వెలయగలక్ష్మీ విభుని పెండ్లికిని బలసి అంకురార్పణమదివో కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు ఆడరో పాడరో అప్సరో గణము వీడే మూలిందరో విభవము నేడు ఆడరో పాడరో అప్సరో గణము ఆడరో పాడరో అప్సరో గణము पर्यन्तां वन्दे गुरुपरम्पराम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यात्परिमितशक्त्या प्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममाणानामनेककोटिब्रह्माण्डानाम्येकतमे पृथिव्यप्तेजो वायुव्राकाशहङ्कारमहतो व्यक्ताख्य सप्तावरुणैरावृते अस्मिन् महति ब्रह्माण्डे आधारदक्तश्रीवराहकूर्मानन्ताष्ट दिग्गजो प्रप्रतिष्ठितानाम् अतल वितल सुतल तल तल रसा तल महातल पातालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानामदो भागे महानालायमानस्य मणिराजश्चेजस्य सहस्रवणाफणिमण्डलमण्डिते ऐरावतपुण्डरीकवामन कुमुदाञ्जनपुष्पदन्त सार्वभौम अष्टदिग्दण्डि शुण्डाद्दण्डोद्धम्बिते अमरावते तेजोवते संयमनरक्षोपते सिन्धुमते गन्धवत्यलकावते दशोमते त्वष्टदेवपुरे विराजिते इन्द्राग्नेयमुनिर्जवरुणवाजुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकान् चलवलयिते लवणेक्षुरासर्पिर्ददिक्षुरसिद्धोदकाख्य सप्तार्णपरिवृते जम्बूप्लक्षकुचक्रौञ्च शाकशाल्मणिपुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयमदृक्षुचिन्त्यपारियात्राख्य सप्तकुलपर्वतविराजिते भारतकिं पुरुष हरेरावृतपत्रास्वकेतुमाला हिरण्यकरमणकुकुरवर्षाख्य नववर्षाणां मध्ये भरतवर्षे भरतखण्डे महाशिरोरुहाकारपञ्चाशत्कोटि योजनविस्तीर्ण भूमण्डले लक्षयोजनविस्तीर्ण जम्बूद्वीपे दण्डकारुण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ते कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे कृष्णाकावेर्योर्मध्यप्रदेशे आदिवराहक्षेत्रे वेङ्कटाचले तदपूर्वेषां दशापरेषां मध्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणाञ्च कुम्भे पाकलोहितदामादिपसङ्गातः कालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः वृत्ते स्थले सूर्यमण्डलपर्यन्तम् आमोद ब्रह्मोद संहोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्यमिति चतुर्विधमोक्षफलसिद्ध्यर्थं श्रीलक्ष्मीनारायणप्रीत्यर्थं भृगुमरी चित्रकस्यपादिभिः कोटिचातुर्लक्षप्रणानेन दिव्यवैदिकविधानेन नानाविधशास्त्रोक्तमार्गेण वेदोक्तप्रकारेण विकनसोक्तप्रकारेण हेमाद्रकन्यादानफलावाप्त्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणकगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रचार्ङ्गगोमोदके नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकानसभगवस्यास्त्रोक्तमार्गेण आङ्गेन स भारस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य पञ्चविधव्योः प्रवर्तमानस्य परतत्विभव्योऽन्तर्यामि अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गेन स भारस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयोक्षादिवसात् उत्पस्ततिलयकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गेन च भारस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य समस्तदेवतामुकुटमुनिगणविजृम्भित
पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गेन च भारस्पत्य भारद्वाज त्रयानुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहार केजोर दिव्याभरणभूषिताय दिव्यकौस्तुमालङ्कृताय दिव्यपीताम्बरधराय दिव्यमाल्योशोभिताय प्रपन्नपारिजाताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्यात्मकनित्ययौवन स्वभावलावण्यतेजो रत्नाकराय अखिलशाखाध्यायिनो अखिललोकपवित्रगोत्राय श्रवणनक्षत्रे मकरराशो जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजुश्यामादर्वण सकलवेदाध्यायिने भार्गवच्चौनोप्नुमान अर्ववेदल पंचारुषेय प्रवरान्वित भार्गवस गोत्रोद्भवे सर्वालंकारवते सुरांगना संसेवित पाधारविंदा श्री महाविष्णोः वक्षस्थल निवासिनी आनंदगुणात्मिका मूल प्रकृति रूपा उत्तरफल्गुनी नक्षत्रे कन्या राशो जाता इमां श्रीदेवी नाम्नी कन्यां वृणीमहे वृणीत्वं दास्यामि ऋग्यजुश्यामादर्वण सकल वेदाध्यायिनी कास्यपावत्सारणैर्ध्रुवत्रयारुषेय प्रवरान्वित काश्यपस गोत्रोद्भवे सर्वालंकारवते सुरांगना संसेवित पाधारविंदा श्री महाविष्णोः अत्यंत मनोहरे अत्यंत सौंदर्यवते रेवती नक्षत्रे मीनराशो जाता कश्यप प्रजापते संकल्पतनयाम् इमां भूदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यामिष्टवेदुभ्यं ब्रह्मलोकचिकेशयेत् कन्यां फलङ्कृतां साध्वीं सुशीलाय सुमेधसे प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धयेत् विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तस्तु मुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु शुभगुं शुभ
प्रजापतिस्सोमकं राजानमसृजतां स्वन्द्रजो वेद अन्वसृज्यन्तां तान् हस्ते कुरुता अतः सीता सावित्रीं माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे वद्दानि सुभगे त्वञ्जेव शरदां सदा श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। प्रजापतिस्सोमकं राजानमसृजतां स्वन्द्रजो वेद अन्वसृज्यन्तां तान् हस्ते कुरुता अतः सीता सावित्रीं माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे बध्नानि सुभगे त्वन्वेव शरदां सदा भूदेव्यै नमः माङ्गल्यधारणं करोमि। मांगल्यधारण मुहूर्तस्तु मुहूर्तोस्तु सुप्रदिष्टितमस्तु शुभगुं शुभ। లక్ష్మీ నారాయణ యోగము కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు వలుద చక్రవాకాలు వనిత కుచాలు వలుద చక్రవాకాలు వనిత కుచాలు తగును ఎట్టుగూడి బెండ్లి యోగమిద్దరికి నీ వేళ అట్టే లక్ష్మీ నారాయణ యోగము అట్టే లక్ష్మీ నారాయణ యోగము लाजहोमं करिष्ये अतिथेन मन्यस्व नमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुवा इमान् लाजानमित्यभिगार्य इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्निरनुमन्यतां यन्नात्मप्रोदे अद्यो लाजानावपन्ते दीर्घायुरस्तु मे पतिरेदन्तां
ज्ञातयो मम स्वाहा इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात्तदग्निरनुमन्यताम् अयन्नात्रुपप्रोदेज्ञो लाजानावपन्ते दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात्तदग्निरनुमन्यताम् यन्नाद्रुपप्रोदेज्ञो लाजानावपन्ते दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा ओम भू स्वाहा ओम भुवस्वाहा ओम सुवस्वाहा ओम भूर्भुवस्सुवस्वाहा अदितेन्वमग्गुस्तान्मदेन्वमग्गुस्ताधरस्वदेन्वमग्गुस्ताः देवदविदप्रासावेः प्राणानायम्यामस्यां सुवदेदो श्री श्रीनिवादत्वामिनः वैवागोचकन्माङ्गमोपासनाख्यो सर्वदोष प्रायश्चित्तार्थम् अतो देवादिवैष्णवं घोष्ये अदितेन मन्यस्वा नमदेन मन्यस्वा धरस्वदेन मन्यस्वा देवदविदप्रसुवा ओम मतो देवावन्दनो यतो विट्टर्विचक्रमे पृथिव्या सुप्तधाम विस्वाहा इदं विट्टर्विचक्रमे त्रयधानद देवदं समो नमस्य भागं द्रे स्वाहा त्रेमदावचक्रमे विट्टर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णाकर्माणि पुष्करेधो अमृतानमुस्पते इन्द्रसयुद्धसगा स्वाहा तद्विष्णो परमं पदकं ददा विट्टन्तजोरयः दिवे वदक्षुराददग्गु स्वाहा तद्विप्राजो विपञ्चमो जाग्रवागं तस्मिन्दते विष्णोर्यत् परमं पदग्गु स्वाहा ओम भू स्वाहा भुवस्वाहा सुवस्वाहा ओम भूर्भुवस्वाहा अदितेन्वमग्गुस्तान्मदेन्वमग्गुस्ताधरस्वदेन्वमग्गुस्ताः देवदविदप्रासावेः प्राणानायम्यामस्यां सुवदितो श्री श्रीनिवादत्वामिनः वैवागोचकन्माङ्गमोपासनाख्यो उपरिट्टादन्तो होमं करिष्येति तेन मन्यस्वा नमदेन मन्यस्वा धरस्वदेन मन्यस्वा देवदविदप्रसुमा इतस्य कर्मणोत्तरे ऋचं यद्वान्यो न विहाकरम् अग्निस्तट्टुकद्वद्वान्तर्वक्तुसुगतं करोतु स्वाहा अग्नये सुटहृदामुदेनां कामानाकुन्तमदेत्रे स्वाहा अग्नये स्वाहा अग्नेनादाय स्वाहा अग्नेनपतये स्वाहा प्रजापतये स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं दैवतममुष्मै स्वाहा अग्नये सुष्टकृते स्वाहा वास्तुपदे नमो वास्तुपतये स्वाहा यन्म आत्माभूतग्निस्तत्पुनरागः जातवेदाविजर्हिणि स्वाहा पुनरग्निचक्षुरदात् पुनरेन्द्रो बृहस्पतिः पुनर्मे स्वायमां चक्रादित्यमुक्षो स्वाहा इष्टेभ्य स्वाहा वसुनिष्टेभ्य स्वाहा बेजुरुत्यै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा एदोष्येति धीमहि स्वाहा समिधे तेजोसे तेजोमयदे स्वाहा यमस्य देव मृत्योर्मोपाय स्वाहा सोमस्य देव चित्तं मे पाहि स्वाहा वाजोर्दिमहि प्राणान्मे पाहि स्वाहा ब्रह्मणोदिमहि बुद्धिं मे पाहि स्वाहा सप्तदे अग्ने समित सप्तदिप्वा सप्तऋषय सप्तधाम प्रियाणि सप्तहोत्रा सप्तदात्वा जन्त सप्तजोनिर्रात्मणस्वा कृतेन स्वाहा अग्निर्भुक्तः स्वाहा वेदर्भुक्तः स्वाहा जोर्भुक्तः स्वाहा अग्निर्जेन्नं वेदिर्जेन्नं जोर्जेन्नं पृथ्वी जेन्नं वोषद्रवसप्तरजैव जेन्नः स्वाहा तदान विद्मा अनुष्टुप्रुतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निशुप्यदो वेदशुप्यदो जौशुप्यदो प्रदेशुप्यदो ब्रह्माद्या शुप्यन्ताम् अदितेन्वमग्गुस्तान्मदेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवदविदप्रासावेः आवाहिक देवताभ्यो नमः यदास्कमदात्तानमदिट्टाभयां गमनार्दङ्गेमाय पुनरागमनाय पवित्रमज पवित्रमे भूजा स्वाहा सर्वसर्वं मे भूजा स्वाहा अक्षतपक्षित्येजोहोमि अक्षतमामे श्रेष्ठां राष्ट्रान्दक्षराजामुदीचामुद्भाजामदराजामार्जयन्तां पाश्चमतः पारदेवपनजा
सर्वान् परिसमोह्य ग्रन्थिं विसृज्याप्रोक्ष्य आप्यायन्तामिति ज्योति आप्यायन्तामापौषधयो मृदां वृषस्मदतो नो वृट्टिमेरयस्वाहा शुद्ध्यन्तान् देवसदनकुं शुद्ध्यन्तान् देवसदन भूतिस्माते लभते नित्युगं सर्वयज्ञकृतं भवेत् अग्निरभारतजोर्भूतिः आदित्यत्सोमो नमः त्रयाजुषं जपदग्ने कश्यपत्यत्रयाजुषं यद्देवानां त्रयाजुषं तन्मे अस्तत्रयाजुषं दीर्घायुत्वाजा बलाजा तथाजा सदञ्चवर्चसे त्रयाजुषम् आपोजिष्टामजोपवस्तानवोर्चेददातना महेरणा जचक्षुषे यो वज्रवदमोरजस्तस्य पादयते अनः उषदेरिव मातरः तस्मा अरङ्गमामभोजश्चक्षजा यजन्वद आपो जनयदाचनः श्रीकृष्णास्मरणं वदङ्केन वाचा मनसेन्द्रियैव बुद्धात्मना वा प्रकृते स्वभावात् करोमि यत्तत्सकलं परस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय नमः पुनर्पाद्यं समर्पयामि ब्रह्मणे नमः सोमाय नमः सर्वोपचारान् समर्पयामि यदा सुखमदास्तानं प्रतिष्ठापयामि क्षोभनार्थं क्षेमाय पुनरागमनाय च अग्निपुरुषाय नमः गुलोपहारं निवेदयामि आद्योपहारं समर्पयामि आदित्यमुपगच्छ तत्स ब्रह्मार्पितमस्तु सर्वं श्रीभूमिनेला समेत श्री श्रीनिवासार्पितमस्तु
కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు, పిడిగిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।